हिरण्यशृङ्गम् वरुणम् प्रपद्ये तीर्थं मे देहि याचितः यन्मया भुक्तमसाधूनां पापेभ्यश्च प्रतिग्रहः यन्मे मनसा वाचा कर्मणा वा दुष्कृतं कृतं तन्न इन्द्रो वरुणो बृहस्पतिः सविता च पुनन्तु पुनः पुनः नमोऽग्नये सुमते नम इन्द्राय नमो वरुणाय नमो वारुण्यै नमोद्भ्यः यदपाङ्क्रूरम् यदमेध्यम् यदशान्तम् तदपगच्छताशनादीपानाद्यच्च उग्रात् प्रतिग्रहात् तन्नो वरुणो राजा पाणिना पापो विरजो निर्मुक्तो मुक्त किल्बिषः कस्य पृष्ठमारुह्य गच्छे ेद्ब्रह्म स लोकतायश्च